श्रीमदेवदीनामदे नमो नमः बब्लुदाय व्याधिने नानामदे नमो नमः हरिकेताय योगविदिने पुष्टानामदे नमो नमः भवतेहेत्ते जगदामदे नमो नमः रुद्राय तथा विनेक्षत्राणामदे नमो नमः सूताय अन्त्याय वनानामदे नमो नमः रोहिताय स्तपदे वृक्षाणामदे नमो नमः मन्त्रिणे वाणिकाय रत्नानामदे नमो नमः भवन्तये वायुस्कृता औषधीनामदे नमो नमः जय भटाय ग्रन्थये देवतीनामदे नमो नमः कृष्णवादिभ्यस्तवान् नमो नमः कृष्णेभ्यो वृषभदिभ्यस्तवान् नमो नमः राधेभ्यो राधपतिभ्यस्तवान् नमो नमः गणेभ्यो गणपतिभ्यस्तवान् नमो नमः विरूपेभ्यो विश्वरूपेभ्यस्तवान् नमो नमः महाभ्यः षोडशेभ्यस्तवान् नमो नमः रथेभ्यो रथेभ्यस्तवान् नमो नमः रथेभ्यः रथपतिभ्यस्तवान् नमो नमः सेनाभ्यः सेनानिभ्यस्तवान् नमो नमः शत्रुभ्यः संग्रहीतृभ्यस्तवान् नमो नमः चक्रभ्यो रथकारेभ्यस्तवान् नमो नमः बलालेभ्यः कर्मारेभ्यस्तवान् नमो नमः पुञ्जस्तेभ्यो हितादिभ्यस्तवो नमो नमः विष्णुभ्यो सर्वगुरुभ्यस्तवो नमो नमः हृदयभ्यस्तनिभ्यस्तवो नमो नमः सोभ्यः स्वपदिभ्यस्तकारामाद्रां ज्वलन्तीं दृष्टां सर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पप्पयस्यं श्रीचन्द्रां प्रभातां यस्यां ज्वलन्तीं श्रियं लोके दावदुष्टां दारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण स्थितां ताम्णे आदित्यवर्णे तपसोदयादो वनस्पतिस्त्वा वृक्षोरबिल्वः तस्य फलानि सुफलानि सन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतमां देवतकीर्तिस्तमन्नाथः प्रादुर्भूतोऽस्मिरास्तेऽस्मिन् देवस्मै तिष्ठमे भक्तमगतिष्ठमे ओं शान्तिः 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 पालय पद्मदाय दाक्षी विश्वप्रिय विष्णुमनोनुकूले पद्मारुग्मं वैशन्तितस्वा यागावद्मासनस्था विपुलगडजटी पद्मभद्राय दाक्षी गम्भीरावर्तना विस्तनवर्णमिता सुप्रवस्त्रोत्तरया लक्ष्मी दिव्ये गजेन्द्रैर्मणिगणगजते स्नापकाय मकुम्भैः नित्यं सा पद्महस्ता ममोऽस्तु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं केरलमुद्रराजतनयां श्रीरङ्गरामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दगणाक्षरभरो ब्रह्मेन्द्र आनन्दकर्तमस्यैव जकेतेषु विस्मृताः अष्टयश्चैत्र पुत्रा श्रीदेव देवता पद्मानने पद्मभूरु पद्माक्षी पद्मशम्भवे पद्मां भजस्वोत्मनीमस्मृति आर्द्रां पुष्करणीं पुष्टिं सुवर्ण आवसृजन्तनिज्ञानजिकेतोऽस्मै गृहे इति देवीं मातरं श्रीं वासे मे गृहे आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातमस्तु पारे सर्वाणि लोकानि विजयधीरः रामाणि कृत्वा विवदने रास्ते लाभापरस्ताज्जमलाजहार चक्रप्रविद्वान् प्रतिशक्तरसः एवं विद्वान् भवति नान्यः पन्थः अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्नो देहनागं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यसम्भोरप्रतिविजयरथाच्च विश्वकर्मणः समोर्तकाली तस्य त्वष्टा तदनुध्रुवमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महापुरुषे विश्वं पुष्टं ग्रामेऽस्मिन् अनाथं पुराणो रुद्रो धनमस्मै क्षेत्रिराय नमः विजयपदे यक्षज्योतिमण्डलाय जयपिता तस्यां रुद्रप्रणीतो मानवः कार्येन्द्र वकिता यष्टंजयष्टमण्डलाय जयपिता तस्यां रुद्रप्रणीतो मानव महासुतमानोद्भगं मानवक्षन्तमतमानवक्षितं मानववदेशब्रह्मोतमातरं प्रियामानस्तर्व रुद्ररीषा मानस्तोगैरनये मानाय मानव